पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोत्तं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि। यस्तनं ज्ञातं खलु? आम् ज्ञातम्। तर्हि अधुना अग्रे गच्छामः। इतः परम् अग्रहणपक्षे अन्यः दोषः दृश्यते। कः दोषः इति चेत् प्लुतावैचः इदुतौ इति एकं वार्तिकम् आरभ्यते। वार्तिकं नाम इदं सूत्रं वस्तुतः। प्लुतावैच इदुतौ इति अष्टमाध्याये द्वितीयपादे एकं सूत्रं पठितमस्ति। अनेन सूत्रेण किम् उच्यते इति चेत् ये प्लुतवर्णाः ये ऐच् वर्णाः सन्ति, प्लुताः ऐकारादयः ये सन्ति, तत्र ऐकारस्य यदा प्लुतः यदा प्लुतावैचः इदुतौ इत्यनेन सूत्रेण ऐकारस्य प्लुतः विधीयते, तदा तदवयवः यः इकारः पुनश्च उकारः वर्तते। ऐकारस्य अवयवः इकारः, औकारस्य अवयवः उकारः। तर्हि ऐकार औकार अवयवः यः इकार उकारः तस्य प्लुतः भवति इति अनेन सूत्रेण उच्यते। प्लुतावैचः इदुतौ इति उक्तमतः। ऐचः यदा प्लुतः विधीयते तदा सः प्लुतः ऐच् वर्णावयवभूतः यः इकारः उकारः इदुतौ इति उक्तम्। इत् उत् इकारः उकारश्च तयोरपि प्लुतः भवति इति अनेन सूत्रेण उच्यते। सम्यक् वा? सूत्रार्थः अवगतः वा? अस्तु, एकवारं पङ्क्तिं पठन्ति वा? प्लुतावैच इदुतौ एतच्च वक्तव्यं यस्य पुनर्गृह्यन्ते गुरोष्टेः इत्येव प्लुत्या तस्य सिद्धम्। अस्तु, प्रतिपदमपि पठन्तु। आम् गुरोष्टेरिति ऐकारो गुरुः तस्य टेरिति सिद्धम्। तन्त्रन्यायश्रयणाच्च गुरोरपि स्थाने प्लुतो भवति देवदत्ते इति। इदानीं तर्हि प्लुतावैचः इदुतौ इत्यनेन सूत्रेण ऐच अवयवभूतः यः इकार उकारश्च तयोः प्लुतः भवति इति अनेन सूत्रेण उच्यते। परन्तु एतस्य सूत्रस्य प्रत्याख्यानं क्रियते। कस्मिन् मते इत्युक्ते ग्रहणपक्षे। ग्रहणवादिनः आशयः कः वर्तते इत्युक्ते तत्र ऐच अवयवभूतः यः इकारः उकारश्च तयोः प्लुतः गुरोरनृतो इत्यनेनैव सूत्रेण साधयितुं शक्यते। कथम् इत्युक्ते तत्र गुरोरनृतो अनन्तस्यापि एकैकस्य प्राचाम् इत्यनेन सूत्रेण टेः टिसंज्ञकस्य गुरुभूतस्य किं विधीयते? इदं प्लुतः विधीयते। सम्यक् वा? तर्हि पश्यन्तु, तेन सूत्रेण गुरोः टेः प्लुतः उच्यते इत्यतः ऐकारे ग्रहणपक्षे अयं विचारः क्रियमाणः वर्तते। ग्रहणपक्षे ऐकारे विद्यमानः अकारः पुनश्च इकारः गृह्यते। सत्यं। तर्हि तत्र ऐकारे इकारस्य टिसंज्ञा अस्ति। अचोन्त्यादि टी इत्यनेन अन्त्यात् अचः परः यः वर्तते तस्य टिसंज्ञा विधीयते इति उक्तत्वात्। तर्हि ऐकारे इकारः टिसंज्ञकः, औकारे उकारः टिसंज्ञकः। सम्यक्? इत्यतः तयोः इकार उकारयोः गुरोरनृतो इत्यनेनैव सूत्रेण प्लुतः सिद्धः। तर्हि पुनः किमर्थं प्लुतावैचः इदुतौ इति सूत्रम् अपेक्षितं? न अपेक्षितं ग्रहणपक्षे इति आक्षेपः। परन्तु
अग्रहणपक्षे तु इदं सूत्रं स्वीकर्तव्यं भवति इति गौरवं भवति। यतः ग्रहणपक्षे तावद् तत्र किम् ऐकारेण अकार इकारयोः ग्रहणं भवति इत्यतः इकारस्य पृथः साधयितुं शक्नुमः। परन्तु अग्रहणपक्षे तु ऐकारेण अकार इकारयोः अवयवयोः ग्रहणं नास्ति। तर्हि गुरोरनृतो इत्यनेन सूत्रेण तत्र साधयितुं न शक्यते। अतः किं कर्तव्यं भवति, किं क्रियते इति चेत् तत्र अग्रहणपक्षे इदं सूत्रं स्वीकर्तव्यं भवति इति गौरवम्। ग्रहणपक्षे सूत्रं न अपेक्षितम्, अग्रहणपक्षे अपेक्षितम् इति गौरवं भवति इति आक्षेपः क्रियते अत्र। अतः तदेव लिख्यते एतच्च वक्तव्यम्। एतच्च इत्युक्ते प्लुतावैचः इदुतौ इति सूत्रं वक्तव्यम् अग्रहणपक्षे इत्याशयः। यस्य पुनर्गृह्यन्ते गुरोष्टेः इत्येव प्लुत्या तस्य सिद्धम्। सम्यक् वा? गुरोरण्डतो इत्यनेन सूत्रेण एव ग्रहणपक्षे तु प्लुतः सिद्ध्यति इत्यतः तत्पक्षे इदं सूत्रं न अपेक्षितम् इत्यतः तत्र लाघवं भवति, अत्र गौरवं भवति इति गौरवरूपः दोषः इति आशयः। स्पष्टं वा? आम् आचार्ये, किन्तु आचार्ये अनेन सूत्रेण एतत् सूत्रं ज्ञापकं न भवति वा? यदि इति अग्रहणपक्षे हा, अग्रहणपक्षे स्वीकर्तव्यं खलु, सत्यं? सत्यं सत्यं। तर्हि अग्रहणपक्षे यदि स्वीकर्तव्यम् अस्ति चेत् अग्रहणपक्षे नास्ति तेन एव ज्ञायते खलु, एतत् सूत्रस्य आवश्यकता अस्ति एव। तथैव एतत् सूत्रं यदि आवश्यकम् अस्ति नास्ति चेत् नास्ति, तत् ग्रहणपक्षे किन्तु नापेक्षितं सूत्रम्। आम् ग्रहणपक्षे न अपेक्षितं, किन्तु अग्रहणपक्षे तु अपेक्षितं खलु। सत्यं। तर्हि एकदेशीय अस्ति तत्र एतत् सूत्रं न एकदेशीयम् इति न अपेक्षितम्। वक्तव्यः। एकदेशीयं नाम ग्रहणवादिनः आशयः सूत्रं न अपेक्षितं मम मते। आम् अग्रहणवादिनः आशयः भवति इत्युक्ते तेषां मते तु अवश्यं वक्तव्यमेव भवति, अन्यथा तद्विना साधयितुं नैव शक्यते इत्यतः। किन्तु सूत्रं तु निर्मितं जातम् अस्ति खलु आचार्य। सत्यं, प्रत्याख्यानं कुर्मः। आम् आम् तथैव अस्तु। ग्रहणपक्षे प्रत्याख्यानं कर्तव्यम्। सम्यक् वा? इति आक्षेपः। इतः परं समाधानं भवत्या यदुक्तं तदेव उच्यते अग्रे। कथञ्चित् सूत्रं वक्तव्यमेव भवति, अतः तदेव स्वीक्रियते इति अग्रे समाधानं भवति, परन्तु आक्षेपस्तु अधुना अयं वर्तते। सम्यक् वा? आम् तर्हि अनेन ज्ञायते खलु आचार्य, यत् एतत् सूत्रेण अपि ज्ञायते खलु यत् तत्र ग्रहणपक्षस्य अग्रहणपक्षे स्वीकर्तव्यं, तेन ग्रहणपक्षः न आवश्यकं, यतोहि एतत् सूत्रस्य एव निर्माणम् अस्ति, तेन अग्रहणपक्षे तर्हि तस्य पुनः रेफस्य ग्रहणम् आवश्यकता नास्ति इति अनेन अपि ज्ञायते खलु आचार्य। रेफस्य ग्रहणं वा? हा, ग्रहणपक्ष अग्रहणपक्ष। रेफविषये इदानीं चिन्तनमेव न क्रियमाणम्। अधुना तु किम् उच्यमानमस्ति इत्युक्ते प्लुतविधानस्य विषयः इदानीम् उच्यमानः अस्ति। प्लुतः कस्य विधीयते इति चेत् अनेन सूत्रेण प्लुतावैचः इदुतौ इत्यनेन सूत्रेण यः ऐच् वर्णः वर्तते तदवयवः यः इत् उत् इकारः उकारश्च तस्य प्लुतः विधीयते अनेन सूत्रेण इति उच्यते। परन्तु ग्रहणपक्षः यः वर्तते तत्र ग्रहणपक्षे इदं सूत्रं वक्तव्यमिति नास्ति, यतः तत्र तु ऐकारे विद्यमानः यः इकारः औकारे विद्यमानः यः उकारः सः गृह्यते इत्यतः स्वतः एव, अर्थात् स्वतः नाम गुरोरनृतो इत्यनेन सूत्रेण एव तत्र तस्य टिसंज्ञा वर्तते इत्यतः सिद्ध्यति। तर्हि तेनैव सिद्ध्यति चेत् पुनः इदं किमर्थं सूत्रम् अपेक्षितं, न अपेक्षितम् इति ग्रहणवादिनः आशयः। किन्तु अवयवं तु वयं न स्वीकुर्मः खलु आचार्य, अवयवम् ग्रहणपक्षे न स्वीक्रियते, ग्रहणपक्षे तु अवयवः स्वीक्रियते खलु। समुदायम् एव शक्तिः खलु। नास्ति, अवयवाः गृह्यन्ते इति पक्षे अवश्यं स्वीकर्तव्यमेव। तर्हि अवयवपक्षे न, एतत् अवयवः स्वीकर्तव्यम्। गृह्यन्ते इति पक्षे सम्यक् गृह्यते इति पक्षे एव उच्यमानमस्ति प्रत्याख्यानं कर्तव्यम् इति। अग्रहणपक्षे तु अपेक्षितम्। अग्रहणपक्षे सूत्रम् अपेक्षितमित्येव गौरवम्। अस्तु
अवगतम्। सम्यक् वा? प्रतिपकारः अग्रे आम्, वदति तत्र तत्र पश्यन्तु, गुरोरनृतो इत्यनेन सूत्रेण गुरोः अवयवः नाम गुरोः अवयवस्य टेः प्लुतः भवति इति उच्यते। गुरोर्नृतो अनन्तस्यापि एकैकस्य प्राचाम् इत्यनेन सूत्रेण तत्र किं क्रियते इत्युक्ते, यः गुरुः वर्तते, गुरुसंज्ञकः, तस्य किं भवति, प्लुतसंज्ञा विधीयते। परन्तु यत्र गुरुरेव टिसंज्ञकः, हा, गुरुवर्णः यः वर्तते सः एव यत्र टिसंज्ञकः तत्र न स्यात् खलु। आम्, किमुच्यते इत्युक्ते, गुरोः अवयवः यः टिसंज्ञकः, नाम गुरोः अवयवस्य टेः प्लुतः विधीयते गुरोर्नृतो इत्यनेन सूत्रेण। तर्हि यत्र गुरुः गुरुवर्णः यः वर्तते सः तस्यैव यत्र टिसंज्ञा अस्ति तत्र तेन सूत्रेण तर्हि प्लुतः न स्यात् खलु। अर्थात् एकेन सूत्रेण एकः एव अर्थः वक्तुं शक्यते खलु इति आशयः। ज्ञायमानं वा? एकेन सूत्रेण एकः अर्थः स्वीक्रियते इति एकः नियमः शब्दः कुत्र अस्ति? एकः शब्दः एकमेव अर्थं खलु वक्ति। एकः शब्दः नानार्थकः खलु आचार्य? इति कथम् उच्यते? सर्वे सर्वार्थवाचकाः इति तन्त्रन्याय भाष्ये। इति सर्वे सर्वार्थवाचकाः इति सत्यं, तत्तु योगिमते। योगिमते। कोऽपि अन्यः कोऽपि यदा किम् अन्यत् किमपि समाधानं नास्ति तदा तद् अन्त्यम् आश्रियते। आमाम्, तत्तु सत्यं। हम्म, परन्तु हम्म, तन्त्रम् इति तन्त्रन्यायः वर्तते एकः, इदं मया पूर्वम् उक्तमस्ति यदि आम्, स्मर्यते। आम्, आमाम्, एकः शब्दः अनेकम् अर्थं वक्ति तन्त्रन्यायमादाय। तन्त्रम् इत्युक्ते तदेव, एकस्य शब्दस्य अनेकार्थपरत्वम्। सम्यक् वा? तर्हि कदाचित् एवं प्रश्नः भवेत्, अनेन सूत्रेण तु गुरोरनृतो इत्यनेन सूत्रेण तु यः गुरुः वर्तते, गुरोः अवयवः यः टिसंज्ञकः, तस्य प्लुतः विधीयते खलु। तर्हि पुनः यत्र गुरुरेव टिसंज्ञकः अस्ति तत्र न स्यात् खलु। कथम् अनेन सूत्रेण अर्थद्वयम् इति चेत्, तत्र तन्त्रन्यायम् आश्रित्य एकस्य शब्दस्य अनेकार्थपरत्वं स्वीक्रियते। तेन च प्रकृति किं क्रियते इत्युक्ते, गुरोः अपि प्लुतः सिद्ध्यति, गुरोः अवयवः यः किं टिसंज्ञकः वर्तते तस्यापि प्लुतः सिद्ध्यति इत्यर्थः अनेन स्वीक्रियते इति ज्ञायते। तन्त्रन्यायम् आदाय। सम्यक् वा? तदेव प्रतिपकारः लिखति, ऐकारः गुरुः तस्य टेः इति सिद्धम्। गुरोरनृतो इत्यनेन सूत्रेणैव ग्रहणपक्षे सिद्धम् इत्यर्थः। तन्त्रन्याय आश्रयणाच्च गुरोरपि स्थाने प्लुतः भवति। पश्यन्तु, केवलं गुरोः अवयवस्य तावदेव इत्यर्थः नास्ति, गुरोः स्थाने अपि प्लुतः साधयितुं शक्यते। तर्हि ऐकारस्यापि सिद्धम्, ऐकारावयवः यः वर्तते इकारः तस्यापि अनेनैव सूत्रेण साधयितुं शक्यते इत्यतः प्लुतावै च इदुतौ इति सूत्रं न वक्तव्यम् इत्याशयः। तन्त्रन्यायाश्रयणाच्च गुरोरपि स्थाने प्लुतः भवति, यथा देवदत्त इति उदाहरणम्। स्पष्टम्? किन्तु आचार्य एतत् न इच्छति तेन तु सूत्रस्य निर्माणम् अस्ति खलु। किम्? एतत् न इच्छति तेन सूत्रनिर्माणम् अस्ति खलु। न इच्छति एतद्देवदत्त इत्युक्ते, हा हा अत्र दकारोत्तरवर्ती एकारस्य तस्य एव प्लुतसंज्ञा खलु इदानीं। सत्यम्। आम् आम्, आम्, इत्युक्ते तत्र यः इकारः अस्ति तस्य। आम्, तर्हि तत् न इच्छति तेन सूत्रनिर्माणम् अस्ति खलु इति मम तद् न आशयः। इच्छति इत्यस्य आशयः कः? अवश्यं तत्र ऐकारे विद्यमानस्य इकारस्य प्लुतः अस्ति एव। तत् कदा परन्तु वक्तुं शक्यते इत्युक्ते ग्रहणपक्षे केवलम्।
यतः ग्रहणपक्षे ऐकारे विद्यमानः इकारः गृह्यते, अग्रहणपक्षे तु ऐकारेण इकारस्य ग्रहणं नास्ति एव। आम् अतः तदा केवलं ऐकारस्य तावदेव प्लुतः। आमाम् एतत् ग्रहणपक्षे अस्ति। सत्यम्। आमाम् ग्रहणपक्षे एकारस्यापि अस्ति इकारस्यापि अस्ति, ऐकारेण इकारः गृह्यते इत्यतः। अग्रहणपक्षे तु तावत् तत्र एकारेण अन्येषाम् अवयवानां ग्रहणं नास्ति इति कृत्वा एकारस्यैव तत्र प्लुतः वर्तते। सम्यक् वा? स्पष्टम् इति भावयामि। तर्हि अधुना कः आक्षेपः कृतः अस्ति इत्युक्ते ग्रहणपक्षे प्लुतावैचः इदुतौ इति सूत्रं न अपेक्षितम्, अग्रहणपक्षे इदं सूत्रम् अपेक्षितम् इति गौरवं भवति इति दोषः, गौरवरूपः दोषः दर्श्यमानः अस्ति इदानीम्। इति चेत् अग्रे तत् समाधानं दीयते। पङ्क्तिं पठन्ति वा? आमाचार्य आक्षेपबाधकभाष्यम् यस्य अपि न गृह्यन्ते तस्य अपि एषः न दोषः, एतत् न्यासः एव। प्रदीपः पठामि आचार्य? प्रदीपः क्रियते न्यास एव इति दर्शयति। व्यपरुक्ते अपि भागयोः विवृततरत्वात् किमस्ति? प्रयत्नभेदादिक एक किमस्ति? ओकारे अस्ति वा आचार्य? प्रयत्नभेदात् इकार ओकाराभ्यां ग्रहणात् अचत्व अभावात्। अच्त्वाभावात्। अचत्वाभावात् वा अचत्वाभावात् अस्ति आचार्य अत्र? अच्त्वाभावात्। अच्त्वाभावात्। अच्त्वाभावात् अस्तु। तर्हि अभावात् एव खलु? आम्, अभावात् अभावात्। आमाम्। अधुना अत्र तर्हि आक्षेपः यः कृतः, आक्षेपः इत्युक्ते गौरवरूपः यः दोषः दर्शितः, सः दोषः इतः परम् अत्र वारयन्ति। कथम् इत्युक्ते यस्य मते ग्रहणं नास्ति, यस्यापि न गृह्यन्ते तस्याप्येषः न दोषः। तत्र किं नास्ति, दोषः न भवति इति दोषं वारयन्ति। कथम् इत्युक्ते तत्र प्लुतावै च इदुतौ इति सूत्रम् अष्टाध्याय्यां कथञ्चित् कृतमेव अस्ति। सत्यं खलु? अष्टाध्याय्यां प्लुतावैचः इदुतौ इति सूत्रं क्रियमाणमेव वर्तते इति कृत्वा ऐकारावयवभूतयोः इकार उकारयोः प्लुतः तेन एव सिद्ध्यति इति वदामः। तत्र कः दोषः? कथञ्चित् सूत्रं तु कृतमेव अष्टाध्याय्यां। हि सूत्रं कृतमेव इत्यतः तेन सूत्रेण तत्र इदानीं किं क्रियते? प्लुतः साध्यते इत्यतः तद् गौरवम् इति वक्तुं न शक्यते। कथञ्चित् सूत्रम् अष्टाध्याय्यां पठितमेव। अतः किं क्रियते तेन? ऐकारावयवभूतयोः इकार उकारयोः किं क्रियते? ऐकारावयवभूतयोः इति न, ऐच अवयवभूतयोः इकार उकारयोः प्लुतः तेन सूत्रेण साध्यते इत्यतः अत्र दोषः नास्ति इति परिहारः क्रियते। सम्यक् वा? अत्र एतत् पुनः वदतु। किं नियमः न भवति वा? कः नियमः? यदि पूर्वसूत्रेण एव उक्तं यत् तस्य पुनः उच्यते चेत् तद् नियमः न भवति वा अत्र? पश्यन्तु, सम्यक्। इदानीं वस्तुतः अत्र पूर्वसूत्रेण साधयितुं न शक्यते। किमर्थम् इत्युक्ते तत्र ऐकारे अकार इकारयोः ग्रहणं भवति, व्यपवृक्तत्वं वर्तते। सत्यम्। ऐकारः व्यपवृक्तः, तथापि तदवयवभूतयोः अकार इकारयोः गुरोरनृतो इत्यनेन सूत्रेण वयं किं कर्तुं न शक्नुमः इत्युक्ते प्लुतः साधयितुं न शक्नुमः। कुतः इति चेत् तत्र वस्तुतः तस्य किम् अस्ति इत्युक्ते प्रत्याहारस्थः यः अकारः इकारः सः विवृतः वर्तते, परन्तु ऐकारावयवभूतयोः तु विवृततरत्वम् अस्ति। सत्यं खलु? प्रत्याहारस्थः विवृतः, ऐकारस्थः यः अस्ति सः विवृततरः। तर्हि तयोः प्रयत्नभेदात् प्रत्याहारस्थस्य किं न भवति?
प्रत्याहारस्थः यः आकारः इकारः तेन ऐकारस्थस्य ग्रहणं भवति। तर्हि तस्य प्लुतविधानार्थम् अवश्यं प्लुतावै च हैदुतौ इति सूत्रं वक्तव्यमेव। ग्रहणपक्षः वा भवतु अग्रहणपक्षः वा भवतु, पक्षद्वयेऽपि सूत्रम् अवश्यम् अपेक्षितमेव। एवम् अवगतं वा? अतः कथञ्चित् सूत्रं तु कर्तव्यमेव अस्ति इत्यतः तेनैव सूत्रेण उभयत्रापि साध्यते। अतः तत्र किमपि गौरवरूपः दोषः इति सर्वं नास्ति। अग्रहणपक्षे तेन यद्यपि साध्यते चेदपि तत् क्लेशः तु न। तदेव तत्र पश्यन्तु प्रतिपकारः लिखति अवश्यकर्तव्यतां दर्शयति। कस्य इत्युक्ते प्लुतावै च हैदुतौ इति सूत्रस्य तत् सूत्रम् अवश्यं वक्तव्यमेव भवति इति अत्र दर्शयति इत्यर्थः। किमर्थम् इति चेत् व्यपवृत्ते अपि ऐकारे इत्यर्थः। व्यपवृत्तेऽपि ऐकार औकारे भागयोः विवृततरत्वात् अवयवः यः वर्तते इकारः उकारश्च तयोः प्रयत्नः कः इति विवृततरः प्रयत्नः अस्ति। तर्हि भागयोः विवृततरत्वात् प्रयत्नभेदात् माहेश्वरस्थस्य विवृतः प्रयत्नः ऐकार औकारस्थस्य विवृततरः इति कृत्वा तयोः प्रयत्नभेदात् इकार उकाराभ्याम् अग्रहणात् प्रत्याहारस्थः यः इकारः उकारश्च तेन ऐकार औकारस्थस्य अग्रहणात् इत्याशयः। अच्त्वाभावात् अच्त्वं नास्ति इत्यतः तस्य प्लुतः न स्यात्। अतः किं कर्तव्यम्? अवश्यं प्लुतावै च हैदुतौ इति सूत्रम् अपेक्षितमेव इत्यतः तत्र अग्रहणपक्षेऽपि तेनैव साध्यते। अतः अत्र दोषः नास्ति इति तत्र समाधानं दीयते। सम्यक् महोदय अत्र केवलम् अकारस्य प्रत्याहारस्थस्य यत् अस्ति तस्यैव विवृततरः नास्ति, इकारस्य उकारस्य अपि अस्ति वा? हा, सत्यं सत्यं विवृततरत्वम्। आमाम्, इत्युक्ते सन्धि अवयवः यः तस्य विवृततरः। एवं प्रत्याहारस्थस्य तु विवृतः वर्तते। आचार्ये एवं तर्हि अकार इकार मध्ये इकारस्य विवृततरः, तर्हि अकारस्य कुत्र? अकार इकार एकारः भवति खलु, तर्हि इकारस्य विवृततर प्रयत्नः अत्र ऐकारे उच्यमानमस्ति, एकारे नास्ति। ऐकारे, हा सत्यं। तर्हि अकारस्य नास्ति वा? अकारस्यापि। तर्हि अकारस्य अपि खलु? आं तथैव अकारस्य अपि तत्र विवृततर एव प्रयत्नः। सत्यं सत्यं। तर्हि सन्ध्यक्षरे सर्वेषां विवृततर एव प्रयत्नः। ऐकार औकारे औकारे एव। आम्, ऐकार औकारे एव। सत्यं सत्यम्। आमामाम्, अस्तु, अवगतम्। तर्हि यः अग्रहणपक्षे एकः इदानीं दोषः दर्शितः, सः दोषः वारितः नास्ति, सः दोषः न भवति इति। इतोपि अग्रे दोषं दर्शयन्ति तुल्यरूपे संयोगे द्विव्यञ्जनविधिः इति कश्चन एकः दोषः भवति। तद्वक्तुम् एकम् अग्रिमं वार्तिकम् आरब्धम्। तुल्यरूपः संयोगः इत्यस्य आशयः कः इत्युक्ते समानव्यञ्जनवर्णद्वयं यत्र भवति, यथा कुक्कुटः इति अस्ति। कुक्कु इति तत्र यः संयोगः वर्तते सः ककारद्वयस्य संयोगः अस्ति तत्र, अर्थात् व्यञ्जनवर्णद्वयमपि समानमस्ति। तर्हि यत्र तुल्यरूपः संयोगः द्विव्यञ्जनरूपः यः तुल्यरूपः संयोगः यत्र वर्तते तत्र व्यञ्जनद्वयमादाय इदानीं किमपि कार्यं कर्तुं न शक्येत। किमर्थम्? शक्यते वा? पुनश्च एकवारं वदति किम् आचार्य? यत्र तुल्यरूपः संयोगः यत्र वर्तते, तुल्यरूपः संयोगः इत्युक्ते समानवर्णद्वयस्य संयोगः यत्र अस्ति तत्र इत्यर्थः। तुल्यरूपः संयोगः यत्र तत्र द्विव्यञ्जन आश्रितः विधिः न भवति। व्यञ्जनद्वयं निमित्तीकृत्य यत् कार्यं विहितं तत् न स्यात्, न सिद्ध्यति इति दोषः उच्यमानः अस्ति।
कुतः न सिद्ध्यति इति वक्तुं शक्यते वा? एकस्य एव रूपेण स्वीक्रियते वा अत्र? व्यञ्जनद्वय अ, द्वयम् इति रूपेण न, परन्तु ककारः एकः एव इति अनेन कुत्रचित् सत्यं तदपि उक्तं किल? सत्यं पश्यन्तु इदानीम् अग्रहणपक्षः अस्माभिः चिन्त्यमानः अस्ति। उक्कु इति तत्र ककारद्वयोः संयोगः अस्ति सत्यं, परन्तु अस्माभिः तु इदानीं किम् उच्यमानम् अग्रहणपक्षः उच्यमानः, तर्हि ककारः एकः एव, सम्यक् खलु? एकः एव आम् वर्णः सः, आम् हम्म, सम्यक्। तर्हि आम् एकः एव वर्णः इत्यतः सः इदानीं नाम तत्र इदानीं संयोगसंज्ञा वक्तुं न शक्नुमः। संयोगसंज्ञा वक्तव्या चेत् आम् वर्णद्वयम् अपेक्षितम्, आम् परन्तु तथैव अस्ति आचार्य। अग्रहणपक्षे तु एकः एव ककारः। आम् तर्हि तस्य गुरुसंज्ञा न भवति ककारोत्तरवर्ति उकारस्य। सत्यं संयोगसंज्ञा एव न स्यात् आदौ। हम्म यदि संयोगसंज्ञा न, तर्हि संयोगसंज्ञायाः अभावात् गुरुसंज्ञा अपि न स्यात्। यदि गुरुसंज्ञा न, तर्हि तत्र प्लुतः अपि न सिद्ध्यति इति दोषः। सत्यम् अत्र कुक्कुट इत्यत्र यः कु इति प्रथमः ककारः वर्तते तस्य प्लुतः विधीयते। संयोगे परे पूर्वस्य गुरुसंज्ञा खलु विधीयते। आम् तर्हि तत्र वस्तुतः कथमस्ति इत्युक्ते कु इति यः संयोगः तं संयोगमादाय पूर्वस्य गुरुसंज्ञा गुरुत्वात् तस्य प्लुतः विधीयते, परन्तु अग्रहणपक्षे तत्र इदानीं किं वक्तुं न शक्नुमः वयं, सः एकः एव ककारः, ककारद्वयं नास्ति, तर्हि तत्र संयोगः अपि नास्ति। यदि संयोगः न, तर्हि संयोगे परे पूर्वस्य गुरुसंज्ञा इत्यपि वक्तुं न शक्यते। यदि गुरुसंज्ञा वक्तुं न शक्यते तर्हि प्लुतः अपि न स्यात् इति दोषः भवति अग्रहणपक्षे। ग्रहणपक्षे तु क्लेशः नास्ति, तत्र तु ककारद्वयम् इति अङ्गीक्रियते, तेन च संयोगसंज्ञा सिद्ध्यति, संयोगत्वात् पूर्वस्य गुरुसंज्ञा गुरुत्वात् तस्य प्लुतः अपि सिद्धः भवति इत्यतः तत्र क्लेशः नास्ति इत्याशयः। स्पष्टम्? आम् स्पष्टम्। एकवारं पङ्क्तिं पठामि, पश्यन्तु। तुल्यरूपे संयोगे द्विव्यञ्जनविधिः, द्विव्यञ्जनविधिः न प्राप्नोति इति दोषः। तुल्यरूपे संयोगे द्विव्यञ्जन आश्रयः विधिः न सिद्ध्यति। यथा उदाहरणं दर्शयन्ति, कुक्कुटः, पिप्पलः, पित्तम् इत्यादिषु अत्र किं न स्यात् इत्युक्ते व्यञ्जनद्वयमादाय यद् संयोगसंज्ञा या विहिता सा न स्यात्। संयोगसंज्ञा न स्यात्, तेन च गुरुसंज्ञा अपि न स्यात्। गुरुसंज्ञा यदि न, तर्हि अत्र यः प्लुतः उच्यमानः सः प्लुतः अपि न स्यात् इति दोषः। यस्य पुनर्गृह्यन्ते तस्य द्वौ ककारौ द्वौ पकारौ द्वौ तकारौ, अतः तत्र संयोगः सिद्ध्यति, संयोगत्वात् गुरुसंज्ञा अपि सिद्ध्यति, गुरुत्वात् प्लुतः अपि सिद्ध्यति ग्रहणपक्षे, परन्तु अग्रहणपक्षे तु दोषः इति आक्षेपः। आचार्ये किन्तु हा। प्लुत संज्ञा तु अन्ते एव भवति खलु, मध्ये कथम् इति न उक्तम्, अन्ते एव भवति इति कुत्र उक्तम्? इति कुत्र उक्तम्? गुरोर्नृतः इत्यत्र एव वा अन्य किमपि अस्ति खलु आचार्य? सूत्रमेकं न स्मरामि इदानीम्। एकं सूत्रमस्ति खलु सम्बोधने, किमपि अस्ति खलु सम्बोधने च इति अस्ति एकम्, तत्र तत्तु सम्बोधनविषये केवलम्। आदेवदत्त आगच्छ इत्यत्र आचार्य अस्ति तत्र तु खलु? देवदत्त इति सम्बोधनम्, अस्तु तथा सम्बोधने, नास्ति अत्र कुत्र सम्बोधन अन्त्यस्य केवलम् इति नास्ति। एवं वा? अस्तु अस्तु अस्तु, तर्हि मध्ये अपि प्लुतसंज्ञा भवितुम् अर्हति। आम् अवश्यम् अवश्यम्, आमाम्। आम् आम्, अस्तु आचार्य। एतावत् स्पष्टमिति तर्हि भावयामि। यदि अद्य एतावत् हा हा अत्र कुक्कुटः इत्यत्र हम्म, प्रथमस्य उकारस्य प्लुतः कृतः अस्ति। सत्यम्। तर्हि इच्छति चेत् अग्रिमस्य अपि कर्तुं शक्नुमः इति वा?
इति न पश्यन्तु अग्रे तत्र संयोगः वर्तते कुक्कु इति ककारद्वयमस्ति खलु एवं किन्तु तत्र यदि संयोगः नास्ति चेत् तर्हि तत्र वयं प्लुतं कर्तुं शक्नुमः वा इति। तर्हि प्लुतः एव न सिद्ध्यति प्लुतः तु गुरुसंज्ञकस्य केवलं खलु प्लुतः आमाम् एवम् यदि तत्र अस्तु। संयोगः नास्ति तर्हि गुरुः संज्ञा एव साधयितुं न शक्यते तर्हि तत्र टकारस्य यदि संयोगः अस्ति इति वयं यदि चिन्तयामः टकारद्वयम् अस्ति चेत् तत्र शक्यते वा इति। तदा सिद्ध्यति सत्यं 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 तर्हि तत्रापि शक्यते इति। तदा साधयितुं शक्यते यदि टकारद्वयम् अन्ते स्यात् अस्तु आचार्य कुक्कुटः मध्ये यत् ककार द्वयमस्ति तस्य किमपि निमित्तमस्ति खलु अग्रहणपक्षे ग्रहणपक्षे इति तु भागः भिन्नः किन्तु कुक्कु अत्र उच्चारणे एव दृश्यते यत् ककारद्वयं भवेत् एव तर्हि अत्र ग्रहणपक्ष अग्रहणपक्ष कथम् आगच्छति सः न आगच्छति तद् अवयवः एव खलु सः ककारद्वयं किन्तु भवेत् एव खलु इत्युक्ते एकः एव कथं ककारः तत्र द्वयम् आवश्यकं खलु उच्चारणे अपि द्वयं दृश्यमानं वर्णद्वयमस्ति इति सत्यं परन्तु अधुना अस्माभिः किम् अग्रहणपक्षः चिन्त्यमानः तर्हि तत्र अवयवः खलु ककारद्वयमपि अवयवत्वेन गृह्यते एकः पूर्णः ककारः अस्ति एकः अर्धककारः अस्ति आम् तर्हि पूर्णकु इति गृह्यते सत्यम् एकः पूर्णककारः कथम् आचार्य क उ अस्ति खलु सत्यं तर्हि कः अर्थः उकारमेलनेन एकः तु पूर्णः सम्यक् खलु तर्हि एकः तदवयवः एवम् एवं स्वीकृतम् अस्तु ग्रहणं नास्ति वस्तुतः भवत्या उच्यमानं यथा तदनुसारमेव अग्रे समाधानं दीयते तत्र श्रूयते एव किम् अस्तु तत् समाधानम् अग्रे पश्यामः एतावत् भवतु अधुना आक्षेपस्तु अवगतः खलु आम् आचार्य अवगतम् एतावत् भवतु अग्रिमं श्वः अनुवर्तयामः अधुना अत्र समापयामः योगेन चित्तस्य पदेन वाचां मलं शरीरस्य च वैद्यकेन योपाकरोतं प्रवरं मुनीनां पतञ्जलिं प्राञ्जलिरानतोऽस्मि धन्यवादः सर्वेभ्यः अपि राम राम धन्यवादः आचार्य नमस्कारः आचार्य शुभदिनं नमस्कारः आचार्य